श्री हरिद्रा गणेश कवच ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रे पठित्वा पाठयित्वा च मुच्यते सर्वसंकटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ओम आमोदश्च शिरः पातु प्रमोदश्च श्रीकोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः गणाक्रीडो नेत्रियुग्मं नासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च उदरे विघ्नहर्ता च लिंगके गजवक्त्रः कटिदेशे एकदन्तो नितम्बके लंबोदरः सदा पातु गुह्यदेशे ममारुणः व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घे गणाधिपः हारिद्रः सर्वदा पातु सर्वांगे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं ग्रहपीडा ज्वरा रोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्येर सदालापैर् यत्रायुर्व्ययतामिया श्री गजानन स्तोत्र देवा ऊचुः गजाननाय पूर्णाय सांख्यरूपमयायते विदेहेन च सर्वत्र संस्थिताय नमो नमः अमेयाय च हेरम्ब परशुधारकाय ते मूषकवाहनायैव विश्वेशाय नमो नमः अनन्तविभवायैव परेषां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्य देहाय गणेशाय नमो नमः स्वानन्दवासिने तुभ्यं शिवस्य कुलदेवता विष्णुआदीनां विशेषेण कुलदेवाय ते नमः योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते सिद्धिबुद्धिपदे नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिकेभ्यश्च मोहदाय नमो नमः लंबोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नप योगिनः स्वां प्रजानन्ति तदाकारा भवन्ति ते तेन त्वं गजवक्त्रश्च किमस्त्वमस्तवां गजानन वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवपाः शुक्रादयश्च शेषाद्याः स्तोतुं शक्त्या भवन्ति नः तथापि सस्तुतोऽसि त्वं स्फूर्त्या तद्दर्शनात्मना एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः सतानुवाच प्रीतात्मा भक्तिभावेन तोषितः
गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत् पठते शृण्वते चैव ब्रह्मभूतप्रदायकं शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ओम आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः गणाक्रीडो नेत्रियुग्मं नासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च उदरे विघ्नहर्ता च लिङ्गके गजवक्त्रः कटिदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातु गुह्यदेशे ममारुणः व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घे गणाधिपः हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्येरसदालापैर् यत्रायुर्व्ययतामिया श्री गजानन स्तोत्रम् देवा ऊचुः गजाननाय पूर्णाय सांख्यरूपमयायते विदेहेन च सर्वत्र संस्थिताय नमो नमः अमेयाय च हेरम्ब परशुधारकाय ते मूषकवाहनायैव विश्वेशाय नमो नमः अनन्तविभवायैव परेषां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्य देहाय गणेशाय नमो नमः स्वानन्दवासिने तुभ्यं शिवस्य कुलदेवता विष्णुआदीनां विशेषेण कुलदेवाय ते नमः योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते सिद्धिबुद्धिपदे नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिकेभ्यश्च मोहदाय नमो नमः लंबोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नप योगिनः स्वां प्रजानन्ति तदाकारा भवन्ति ते तेन त्वं गजवक्त्रश्च किमस्त्वमस्तवां गजानन वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवपाः शुक्रादयश्च शेषाद्याः स्तोतुं शक्त्या भवन्ति नः तथापि सस्तुतोऽसि त्वं स्फूर्त्या तद्दर्शनात्मना एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः सतानुवाच प्रीतात्मा
भक्तिभावेन तोषितः गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत् पठते शृण्वते चैव ब्रह्मभूतप्रदायकं शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ओम आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः गणाक्रीडो नेत्रियुग्मं नासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च उदरे विघ्नहर्ता च लिङ्गके गजवक्त्रः कटिदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातु गुह्यदेशे ममारुणः व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घे गणाधिपः हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं ग्रहपीडा ज्वरा रोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्येरसदालापैर् यत्रायुर्व्ययतामिया श्री गजानन स्तोत्रम् देवा ऊचुः गजाननाय पूर्णाय सांख्यरूपमयायते विदेहेन च सर्वत्र संस्थिताय नमो नमः अमेयाय च हेरम्ब परशुधारकाय ते मूषकवाहनायैव विश्वेशाय नमो नमः अनन्तविभवायैव परेषां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्य देहाय गणेशाय नमो नमः स्वानन्दवासिने तुभ्यं शिवस्य कुलदेवता विष्णुआदीनां विशेषेण कुलदेवाय ते नमः योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते सिद्धिबुद्धिपदे नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिकेभ्यश्च मोहदाय नमो नमः लंबोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नप योगिनः स्वां प्रजानन्ति तदाकारा भवन्ति ते तेन त्वं गजवक्त्रश्च किमस्त्वमस्तवां गजानन वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवपाः शुक्रादयश्च शेषाद्याः स्तोतुं शक्त्या भवन्ति नः तथापि सस्तुतोऽसि त्वं स्फूर्त्या तद्दर्शनात्मना एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः
सतानुवाच प्रीतात्मा भक्तिभावेन तोषितः। गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत्। पठते शृण्वते चैव ब्रह्मभूतप्रदायकं। शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रे। पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात्। अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत्। सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। ॐ आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि। सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः। गणाक्रीडो नेत्रियुग्मं नासायां गणनायकः। गणक्रीडान्वितः पातु वदने सर्वसिद्धये। जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा। विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि। गणानां नायकः पातु बाहुयुग्मं सदा मम। विघ्नकर्ता च उदरे विघ्नहर्ता च लिङ्गके। गजवक्त्रः कटिदेशे एकदन्तो नितम्बके। लम्बोदरः सदा पातु गुह्यदेशे ममारुणः। व्यालयज्ञोपवीति मां पातु पादयुगे सदा। जापकः सर्वदा पातु जानुजङ्घे गणाधिपः। हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः। य इदं प्रपठे नित्यं गणेशस्य महेश्वरी। कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं। सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं। सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं। सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं। ग्रहपीडा ज्वरा रोगा ये चान्ये गुह्यकादयः। पठनाद्धारणादेव नाशमायन्ति तत्क्षणात्। धनधान्यकरं देवी कवचं सुरपूजितं। समं नास्ति महेशानि त्रैलोक्ये कवचस्य च। हारिद्रस्य महादेवी विघ्नराजस्य भूतले। किमन्येरसदालापैर्यत्रायुर्व्ययतामिया। श्रीगजाननस्तोत्रम् देवा ऊचुः गजाननाय पूर्णाय सांख्यरूपमयायते। विदेहेन च सर्वत्र संस्थिताय नमो नमः। अमेयाय च हेरम्ब परशुधारकाय ते। मूषकवाहनायैव विश्वेशाय नमो नमः। अनन्तविभवायैव परेषां पररूपिणे। शिवपुत्राय देवाय गुहाग्रजाय ते नमः। पार्वतीनन्दनायैव देवानां पालकाय ते। सर्वेषां पूज्य देहाय गणेशाय नमो नमः। स्वानन्दवासिने तुभ्यं शिवस्य कुलदेवता। विष्णादीनां विशेषेण कुलदेवाय ते नमः। योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते। सिद्धिबुद्धिपदे नाथ सिद्धिबुद्धिप्रदायिने। मायिने मायिकेभ्यश्च मोहदाय नमो नमः। लंबोदराय वै तुभ्यं सर्वोदरगताय च। अमायिने च मायाया आधाराय नमो नमः। गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नप। योगिनः स्वां प्रजानन्ति तदाकारा भवन्ति ते। तेन त्वं गजवक्त्रश्च किं स्तुमस्तवां गजानन। वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवपाः। शुक्रादयश्च शेषाद्याः स्तोतुं शक्त्या भवन्ति नः। तथापि सस्तुतोऽसि त्वं स्फूर्त्या तद्दर्शनात्मना।
एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः सतानुवाच प्रीतात्मा भक्तिभावेन तोषितः। गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत् पठते शृण्वते चैव ब्रह्मभूतप्रदायकं। शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात्। अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। ॐ आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः। गणाक्रीडो नेत्रियुग्मं नासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये। जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि। गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च उदरे विघ्नहर्ता च लिङ्गके। गजवक्त्रः कटिदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातु गुह्यदेशे ममारुणः। व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घे गणाधिपः। हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी। कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं। ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायन्ति तत्क्षणात्। धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च। हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्येरसदालापैर्यत्रायुर्व्ययतामिया। श्रीगजाननस्तोत्रम् देवा ऊचुः गजाननाय पूर्णाय सांख्यरूपमयायते विदेहेन च सर्वत्र संस्थिताय नमो नमः। अमेयाय च हेरम्ब परशुधारकाय ते मूषकवाहनायैव विश्वेशाय नमो नमः। अनन्तविभवायैव परेषां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः। पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्य देहाय गणेशाय नमो नमः। स्वानन्दवासिने तुभ्यं शिवस्य कुलदेवता विष्णुआदीनां विशेषेण कुलदेवाय ते नमः। योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते। सिद्धिबुद्धिपदे नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिकेभ्यश्च मोहदाय नमो नमः। लंबोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाया आधाराय नमो नमः। गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नप योगिनः स्वां प्रजानन्ति तदाकारा भवन्ति ते। तेन त्वं गजवक्त्रश्च किमस्त्वमस्तवां गजानन वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवपाः शुक्रादयश्च शेषाद्याः स्तोतुं शक्त्या भवन्ति नः। तथापि सस्तुतोऽसि त्वं
स्फूर्त्या तद्दर्शनात्मना एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः सतानुवाच प्रीतात्मा भक्तिभावेन तोषितः गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत् पठते शृण्वते चैव ब्रह्मभूतप्रदायकं शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ओम आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः गणाक्रीडो नेत्रियुग्मं नासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च उदरे विघ्नहर्ता च लिङ्गके गजवक्त्रः कटिदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातु गुह्यदेशे ममारुणः व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घे गणाधिपः हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्येरसदालापैर् यत्रायुर्व्ययतामिया श्रीगजानन स्तोत्रम् देवा ऊचुः गजाननाय पूर्णाय सांख्यरूपमयायते विदेहेन च सर्वत्र संस्थिताय नमो नमः अमेयाय च हेरम्ब परशुधारकाय ते मूषकवाहनायैव विश्वेशाय नमो नमः अनन्तविभवायैव परेषां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्य देहाय गणेशाय नमो नमः स्वानन्दवासिने तुभ्यं शिवस्य कुलदेवता विष्णुआदीनां विशेषेण कुलदेवाय ते नमः योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते सिद्धिबुद्धिपदे नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिकेभ्यश्च मोहदाय नमो नमः लंबोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाया आधाराय नमो नमः गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नप योगिनः स्वां प्रजानन्ति तदाकारा भवन्ति ते तेन त्वं गजवक्त्रश्च किमस्त्वमस्तवां गजानन वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवपाः शुक्रादयश्च शेषाद्याः स्तोतुं शक्त्या भवन्ति नः
तथापि सस्तुतोऽसि त्वं स्फूर्त्या तद्दर्शनात्मना। एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः सतानुवाच प्रीतात्मा भक्तिभावेन तोषितः। गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत् पठते शृण्वते चैव ब्रह्मभूतप्रदायकं। शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात्। अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। ओम आमोदश्च शिरः पातु प्रमोदश्च श्रीकोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः। गणाक्रीडो नेत्रियुग्मं नासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये। जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि। गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च उदरे विघ्नहर्ता च लिङ्गके। गजवक्त्रः कटिदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातु गुह्यदेशे ममारुणः। व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घे गणाधिपः। हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः। य इदं प्रपठे नित्यं गणेशस्य महेश्वरी। कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं। ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायन्ति तत्क्षणात्। धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च। हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्येरसदालापैर् यत्रायुर्व्ययतामिया। श्रीगजाननस्तोत्रम् देवा ऊचुः गजाननाय पूर्णाय सांख्यरूपमयायते विदेहेन च सर्वत्र संस्थिताय नमो नमः। अमेयाय च हेरम्ब परशुधारकाय ते मूषकवाहनायैव विश्वेशाय नमो नमः। अनन्तविभवायैव परेषां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः। पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्य देहाय गणेशाय नमो नमः। स्वानन्दवासिने तुभ्यं शिवस्य कुलदेवता विष्णुआदीनां विशेषेण कुलदेवाय ते नमः। योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते। सिद्धिबुद्धिपदे नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिकेभ्यश्च मोहदाय नमो नमः। लंबोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाया आधाराय नमो नमः। गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नप योगिनः स्वां प्रजानन्ति तदाकारा भवन्ति ते। तेन त्वं गजवक्त्रश्च किमस्त्वमस्तवां गजानन वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवपाः शुक्रादयश्च शेषाद्याः
स्तोतुं शक्त्या भवन्ति नः तथापि सस्तुतोऽसि त्वं स्फूर्त्या तद्दर्शनात्मना एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः सतानुवाच प्रीतात्मा भक्तिभावेन तोषितः गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत् पठते शृण्वते चैव ब्रह्मभूतप्रदायकं शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ॐ आमोदश्च शिरः पातु प्रमोदश्च श्रीकोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः गणाक्रीडो नेत्रियुग्मं नासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च उदरे विघ्नहर्ता च लिङ्गके गजवक्त्रः कटिदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातु गुह्यदेशे ममारुणः व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घे गणाधिपः हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्येरसदालापैर् यत्रायुर्व्ययतामिया श्रीगजानन स्तोत्रम् देवा ऊचुः गजाननाय पूर्णाय सांख्यरूपमयायते विदेहेन च सर्वत्र संस्थिताय नमो नमः अमेयाय च हेरम्ब परशुधारकाय ते मूषकवाहनायैव विश्वेशाय नमो नमः अनन्तविभवायैव परेषां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्य देहाय गणेशाय नमो नमः स्वानन्दवासिने तुभ्यं शिवस्य कुलदेवता विष्णुआदीनां विशेषेण कुलदेवाय ते नमः योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते सिद्धिबुद्धिपदे नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिकेभ्यश्च मोहदाय नमो नमः लंबोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाया आधाराय नमो नमः गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नप योगिनः स्वां प्रजानन्ति तदाकारा भवन्ति ते तेन त्वं गजवक्त्रश्च किमस्त्वमस्तवां गजानन वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवपाः
शुक्रादयश्च शेषाद्याः स्तोतुं शक्त्या भवन्ति नः तथापि सस्तुतोऽसि त्वां स्फूर्त्या तद्दर्शनात्मना एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः सतानुवाच प्रीतात्मा भक्तिभावेन तोषितः गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत् पठते शृण्वते चैव ब्रह्मभूतप्रदायकं शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ओम आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः गणाक्रीडो नेत्रियुग्मं नासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च उदरे विघ्नहर्ता च लिङ्गके गजवक्त्रः कटिदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातु गुह्यदेशे ममारुणः व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घे गणाधिपः हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्येरसदालापैर् यत्रायुर्व्ययतामिया श्रीगजानन स्तोत्रम् देवा ऊचुः गजाननाय पूर्णाय सांख्यरूपमयायते विदेहेन च सर्वत्र संस्थिताय नमो नमः अमेयाय च हेरम्ब परशुधारकाय ते मूषकवाहनायैव विश्वेशाय नमो नमः अनन्तविभवायैव परेषां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्य देहाय गणेशाय नमो नमः स्वानन्दवासिने तुभ्यं शिवस्य कुलदेवता विष्णुआदीनां विशेषेण कुलदेवाय ते नमः योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते सिद्धिबुद्धिपदे नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिकेभ्यश्च मोहदाय नमो नमः लंबोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नप योगिनः स्वां प्रजानन्ति तदाकारा भवन्ति ते तेन त्वं गजवक्त्रश्च किमस्त्वमस्तवां गजानन वेदादयो विकुण्ठाश्च
शंकराद्याश्च देवपाः शुक्रादयश्च शेषाद्याः स्तोतुं शक्त्या भवन्ति नः तथापि सस्तुतोऽसि त्वं स्फूर्त्या तद्दर्शनात्मना एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः सतानुवाच प्रीतात्मा भक्तिभावेन तोषितः गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत् पठते शृण्वते चैव ब्रह्मभूतप्रदायकं शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिय पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ओम आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः गणाक्रीडो नेत्रियुग्मं नासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च उदरे विघ्नहर्ता च लिंगके गजवक्त्रः कटिदेशे एकदन्तो नितम्बके लंबोदरः सदा पातु गुह्यदेशे ममारुणः व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घे गणाधिपः हारिद्रः सर्वदा पातु सर्वांगे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं ग्रहपीडा ज्वरा रोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्येरसदालापैर् यत्रायुर्व्ययतामिया श्री गजानन स्तोत्रम् देवा ऊचुः गजाननाय पूर्णाय सांख्यरूपमयायते विदेहेन च सर्वत्र संस्थिताय नमो नमः अमेयाय च हेरम्ब परशुधारकाय ते मूषकवाहनायैव विश्वेशाय नमो नमः अनन्तविभवायैव परेषां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः स्वानन्दवासिने तुभ्यं शिवस्य कुलदेवता विष्णुआदीनां विशेषेण कुलदेवाय ते नमः योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते सिद्धिबुद्धिपदे नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिकेभ्यश्च मोहदाय नमो नमः लंबोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नप योगिनः स्वां प्रजानन्ति तदाकारा भवन्ति ते तेन त्वं गजवक्त्रश्च किमस्त्वमस्तवां गजानन
वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवपाः शुक्रादयश्च शेषाद्याः स्तोतुं शक्त्या भवन्ति नः तथापि सस्तुतोऽसि त्वां स्फूर्त्या तद्दर्शनात्मना एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः सतानुवाच प्रीतात्मा भक्तिभावेन तोषितः गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत् पठते शृण्वते चैव ब्रह्मभूतप्रदायकं शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ओम आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः गणाक्रीडो नेत्रियुग्मं नासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च युधरे विघ्नहर्ता च लिङ्गके गजवक्त्रः कटिदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातु गुह्यदेशे ममारुणः व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घे गणाधिपः हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्येरसदालापैर् यत्रायुर्व्ययतामिया श्रीगजानन स्तोत्रम् देवा ऊचुः गजाननाय पूर्णाय सांख्यरूपमयायते विदेहेन च सर्वत्र संस्थिताय नमो नमः अमेयाय च हेरम्ब परशुधारकाय ते मूषकवाहनायैव विश्वेशाय नमो नमः अनन्तविभवायैव परेषां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्य देहाय गणेशाय नमो नमः स्वानन्दवासिने तुभ्यं शिवस्य कुलदेवता विष्णुआदीनां विशेषेण कुलदेवाय ते नमः योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते सिद्धिबुद्धिपदे नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिकेभ्यश्च मोहदाय नमो नमः लंबोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नपा योगिनः स्वां प्रजानन्ति
तदाकारा भवन्ति ते। तेन त्वं गजवक्त्रश्च किमस्त्वमस्तवां गजानन। वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवपाः। शुक्रादयश्च शेषाद्याः स्तोतुं शक्त्या भवन्ति नः। तथापि सस्तुतोऽसि त्वं स्फूर्त्या तद्दर्शनात्मना। एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः। सतानुवाच प्रीतात्मा भक्तिभावेन तोषितः। गजानन उवाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत्। पठते शृण्वते चैव ब्रह्मभूतप्रदायकम्।